ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अच्चसन्धिप्रकरणे भवामः। अस्य प्रकरणस्य अस्माकं 24 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः सर्वादौ वासुप्यापिशलेः इति सूत्रमादाय व्याख्यानं श्रुतं। तस्य सूत्रस्य अवगमनं च कृतम्, उदाहरणानि दृष्टानि। ततः परं सूत्रं पठितम् एङिपररूपं पठ्यमानं वर्तते। तत्र गतसूत्रं यत् पठितं वासुप्यापिशलेः, तत्र अवर्णान्तात् उपसर्गात् ऋकारादौ धातौ परे वृद्धिरेकादेशो वा स्यात् इति अर्थः ज्ञातः। तत्रैवोक्तम् आपिशलिग्रहणं पूजार्थं प्रार्षभीयति प्रर्षभीयति इति विकल्पेन वृद्ध्या गुणयुक्तमुदाहरणमपि वृद्धियुक्तमुदाहरणमपि लब्धम्। तत्र लुवर्णस्यापि ग्रहणं भवति, अतः उपाल्कारयति उपल्कारयति इति उदाहरणद्वयमपि सिद्ध्यति। तपरत्वात् दीर्घेन इति, नाम दीर्घे परतः वृद्धिर्न भवति, परन्तु गुणे एव भवति, अतः उपर्कारयति इत्येव, न तु उपार्कारयति इति। ह्रस्वः ऋवर्णः यदा परतः भवति कस्यचित् धातोः आद्यः वर्णः, तदा तु वृद्धिरेव, वृद्धिः विकल्पेन, अन्यथा वृद्धिर्विकल्पेन न इत्यर्थः। तदनन्तरं सूत्रम् एङिपररूपम् इति पठितं। तस्य अवर्णान्तात् उपसर्गात् एङादौ धातौ परे पररूपमेकादेशः स्यात् इति अर्थः दृष्टः। तत्र प्रेजते उपोषति इति उदाहरणद्वयं साधितं। तत्र प्रएजते इत्यवस्थायां वृद्धिः प्राप्ता भवति, परन्तु एङिपररूपम् इत्यनेन नित्यमेव तत्र पररूपे सति प्रेजते इति रूपं सिद्ध्यति। एवमेव उपोषति इत्यत्रापि नित्यतया वृद्धिः प्राप्ता भवति, परन्तु नित्यतया पररूपमेव भवति, उपोषति इति रूपं सिद्ध्यति। ततः कश्चन विशिष्टः सिद्धान्तः अत्र अस्माभिः चर्चितुम् आरब्धः वर्तते। तत्रोक्तं नाम इह वासुपि इत्यनुवर्त्य वाक्यभेदेन व्याख्येयम् इत्युक्तम्। नाम वासुप्यापिशलेः इत्यस्मात् सूत्रात् वासुभि इत्यस्य अनुवर्तनं कर्तव्यं, पुनश्च वाक्यभेदेन व्याख्येयं। वाक्यभेदेन नाम तत्र भिन्नम् एव एकं सूत्रार्थं कुर्मः इति। एवं खलु, तेन सूत्रार्थः लप्स्यते यत् एङादौ सुब्धातौ वा इति। एवं खलु, तत्र एडकीयति इत्यस्य क्रियापदस्य रूपसिद्धिः अस्माभिः कृता। तत्र च तस्मात् पूर्वम् अवर्णान्तः कश्चन उपसर्गः भवति यदि, तर्हि पूर्वपरयोः स्थाने केवलं पररूपमेव न, परन्तु वृद्धिरपि भवति, अतः उपैडकीयति इत्यपि रूपं भवति इति पठितम्। एतावान् विषयः गतपाठे अस्माभिः चर्चितः। इदानीं तत्र
अग्रिमः विषयः अस्ति अत्र अस्माभिः आरब्धव्यः। 43 च पाठः अत्र आरब्धः भवति। विषयः सः एव अस्ति, परन्तु यत्र अस्माभिः पाठः त्यक्तः व्याख्यायां मूले च, ततः अग्रे अस्माभिः चर्च्यते। तत्र गतपाठे बालमनोरमायाः अन्तिमा पङ्क्तिः इत्थम् आसीत्, तच्च नैकवाक्यतया सम्बध्यते, तच्च न एकवाक्यतया, नाम एकवाक्यतया न सम्बध्यते इति। नाम एङिपररूपम् इत्यत्र वासुपि इति यदनुवर्तते इति। एवं खलु? नाम वासुपि इति द्वयोः पदयोः एङिपररूपम् इत्यनेन पदेन सह एकवाक्यतां विधाय तत्र अवर्णान्तादुपसर्गाद् एङादौ धातौ परे पररूपमेकादेशः विकल्पेन स्यात्। तत्रापि एङादिः धातुः कीदृशः? एङादिः सुबन्तः धातुः यदा परतः भवति तदा। तर्हि एतादृशः सूत्रार्थः लब्धः स्यात्। अवर्णान्तादुपसर्गाद् एङादौ धातौ परे पररूपमेकादेशः स्यात्, एतादृशः तु सूत्रार्थः एव न लभ्येत। तर्हि तदर्थं किं कर्तव्यं? तदर्थम् अत्र वाक्यान्तरमेव कर्तव्यं, नाम सूत्रस्य वाक्यान्तरमेव कर्तव्यम्। अपि च तत्र एकवाक्यपरम् एव सूत्रार्थं वयं न प्राप्नुयामः। तदर्थं विशेषेण अत्र व्याख्यानं तु क्रियमाणमेव अस्ति, नाम भिन्नमेव सूत्रार्थं, नाम द्वितीयं किञ्चन सूत्रार्थं करिष्यामः यदा सुपि च इति पदम् अनुवृत्तं भविष्यति। परन्तु अत्र सुपि च नाम तत्र सुब्धातौ परतः कीदृशे सुब्धातौ परतः? एङादौ सुब्धातौ परतः इति यदि व्याख्यानं कुर्मः तर्हि तत्र प्रेजते उपोषति इत्यत्र सर्वदा पररूपमेव न स्यात्। कुतः? यथा एजते इति सुब्धातुः नास्ति, अर्थात् नामधातुः नास्ति। ओषति इत्यपि नामधातुः नास्ति, अतः उपोषति प्रेजते इत्यादौ पररूपमेव न स्यात्, सर्वथा वृद्धिरेव स्यात्। अतः प्रैजते उपौषति इति अनिष्टरूपद्वयं लभ्येत। एवं खलु? तदेव च अत्र कथयन् अस्ति एषः। तथा सति, नाम एकवाक्यतया एव यदि वयं सूत्रार्थं कथयामः, एङादौ सुब्धातौ परतः पूर्वपरयोः स्थाने वा पररूपं स्यात् इति यदि कथयामः, तर्हि सुब्धातुः एजते इति नास्ति खलु, ओषति इत्यपि नास्ति खलु। अतः पूर्वपरयोः स्थाने तत्र वृद्धिरेकादेशः एव स्यात्। अतः प्रैजते उपौषति इत्यादीनि अनिष्टानि रूपाणि लभ्येरन्। अतः एव कथितवान् खलु, तथा सति अवर्णान्तात् उपसर्गाद् एङादौ सुब्धातुः परे पररूपमेकादेशः वा स्यात् इत्यर्थः स्यात्। नाम एतादृशः अनपेक्षितः अर्थः लभ्येत कथयति। एवं सति प्रेजते उपोषति इत्यत्र नित्यं पररूपं न स्यात्। तर्हि प्रेजते उपोषति इत्यत्र नित्यतया पररूपं न स्यात्, यत्तु नित्यतया एव अपेक्षितं वर्तते। एवं खलु? वैकल्पिकः अपि न स्यात्। कुतः? यतः एजते ओषति इति नामधातुत्वं न भजते इत्यतः। एवं किल? अतः अग्रे कथयति, अतः वाक्यभेदेन व्याख्येयं, वाक्यभेदेन एव अत्र व्याख्या कर्तव्या इत्युच्यते। एवं खलु?
अग्रे कथयति एङि पररूपमिति प्रथमं वाक्यं नाम कथं तद्वाक्यभेदेन किं तद्वाक्यद्वयम् इति तदुच्यमानम् अस्ति। एङि पररूपमिति इति प्रथमं वाक्यम् अवर्णान्तात् उपसर्गात् एङादौ धातौ परे पररूपमेकादेशः स्यात् इति तदर्थः। नाम प्रथमं यद्वाक्यम् अत्र भवति एवं खलु। वासुपि इति अनुवृत्तिं विनैव तत्र एङि पररूपं भवति। नाम एङि परतः पररूपमेकादेशः स्यात् यदा एङादौ सः धातुः एङादिः धातुः सः यदा अवर्णान्तात् उपसर्गात् परतः भवति इति प्रथमस्य वाक्यस्य अयमर्थः सम्पद्यते। नाम अत्र सरलः विषयः, नाम यः अर्थः अस्माभिः सूत्रस्य पठितः तत्र प्रेजते उपोषति इति रूपाणाम् इति रूपयोः साधनाय सः एव मूले उक्तः सूत्रार्थः एव तस्य प्रथमवाक्यत्वेन परिगण्यते इति। अग्रे कथयति वासुपीति द्वितीयं वाक्यम् इति। वासुपीति अन्यद्वाक्यं तत्र भवति। कथयति तत्र एङि पररूपम् इत्यनुवर्तते। नाम वासुपीति यद्वितीयं वाक्यं यच्च अनुवृत्तितया अस्माभिः यत्र स्वीकृतं वर्तते तत्र एङि पररूपम् इत्यस्य अनुवर्तनं कर्तव्यम् एवं खलु। धातौ उपसर्गाद् इत्यादि च उपसर्गादृधातौ इत्यस्मात् धातौ अपि उपसर्गाद् इत्यपि इत्यर्थः। ततश्च उक्तपररूपविषये नाम यत्पररूपम् उक्तं प्रथमेन वाक्येन सुब्धातौ परे नाम नामधातुः यदा परतः भवति सः अपि कीदृशः एङादिः पररूपं वा स्यात् विकल्पेन पररूपं भवति इति अर्थः द्वितीयस्य वाक्यस्य लभ्यते। नाम किमपि नास्ति, वासुपि इति अनुवर्तनं यत् स्वीक्रियते तद् अनुवृत्तिपदद्वयं सर्वात्मना एङि पररूपम् इत्यस्मिन् सूत्रे एव मिलित्वा अथवा तेन सूत्रेण एव मिलित्वा एकमेव सूत्रार्थं यथा न कुर्यात् भिन्नं भिन्नं सूत्रार्थद्वयं लभ्येत तदर्थम् अत्र वाक्यभेदपरिकल्पना क्रियते। सा च एषा वाक्यभेदपरिकल्पना लक्ष्यं मनसि कृत्य एव तत्र प्रेजति उपोषति इत्यत्र सर्वात्मना नित्यं पररूपमेव अपेक्षितम्। उपेडकीयति उपैडकीयति इत्यत्र तु विकल्पेन वृद्धिरपेक्षिता इति कृत्वा तत्र एवं रीत्या वाक्यभेदपरिकल्पना क्रियते गतसूत्रात् वासुपि इत्यनयोः पदयोः अनुवर्तनं विधाय। तदाह तेनेति नाम उक्तरीत्या वाक्यभेदाश्रयणेन मूले उक्तं खलु तेन एङादौ सुब्धातौ वा इति अपरः सूत्रार्थः लभ्यते। मूले यदुक्तं तस्य एव मूले उक्तस्य अपरस्य सूत्रार्थस्य एव व्याख्यानम् अत्र अधः क्रियमाणम् अस्ति। किं कथयति उक्तरीत्या नाम वाक्यभेदाश्रयणेन नाम भिन्नं वाक्यं यद्वर्तते तस्य परिकल्पनेन एङादौ सुब्धातौ नाम एङादिः सुब्धातुः यः भवति तादृशसुब्धातौ परतः पररूपं पाक्षिकं भवति। नाम विकल्पेन पररूपं भवति। एकस्मिन् पक्षे पररूपं भवति अपरस्मिन् पक्षे पररूपं न भवति इत्यर्थः। तदितरधातौ तु नित्यम् इत्यर्थः एवं खलु। तस्मात् भिन्नः यदि धातुः वर्तते यथा एजते ओषति इत्यत्र एज्रि ओषृ इति धातुः यः पठितः सः नामधातुः न शुद्धः धातुः वर्तते। मूलधातुरेव सः वर्तते इति कृत्वा तत्र तु नित्यतयैव पररूपं भवति इति। अतः अपेक्षितानि रूपाणि सर्वाणि सिद्ध्यन्ति। प्रेजति उपोषति इत्यत्र नित्यतया एव पररूपं भवति। उपेडकीयति उपैडकीयति इत्यत्र पाक्षिकं पररूपं भवति अपरस्मिन् पक्षे वृद्धिरपि भवति इति तत्र उच्यते विषयः। एवं खलु इति एतावान् विशेषः
अस्मिन् सूत्रे वर्तते। इदानीम् अत्रैव पररूपस्य क्षेत्रे तत्र वार्तिकान्तरं पठ्यते। वार्तिकञ्च तत्र एवं भवति, एवे च नियोगे इति। तत्र एवे इति एव इति अव्ययस्य सप्तमी विभक्तेः एकवचनं भवति। वस्तुतः अव्ययस्य सप्तम्यन्तं रूपं न भवति, परन्तु एव इत्यस्य निर्देशविधानार्थं तत्र प्रकृतिवत् अनुकरणं कृत्वा, नाम प्रकृतेः अनुकरणं विधाय विभक्तिनिर्देशार्थं तस्य अनव्ययत्वेन अपि रूपाणि तत्र भवन्ति। एषा रीतिः शास्त्रे एव भवति, लोके न भवति। लोके वयम् एवः, एवौ, एवे अथवा एवे, एवयोः, एवेषु एवं प्रयोक्तुं न शक्नुमः। शास्त्रीयस्य कार्यस्य निर्वाहाय एव एवम् अव्ययानां प्रकृतेः अनुकरणं विधाय तेषां शब्दरूपाणां यथा विभक्तिवचनव्यवहारः भवति, तद्वत् एतेषामपि अव्ययानामपि विभक्तिवचनव्यवहारः क्रियते, प्रकृतिवदनुकरणं भवति इति। तत् पूर्वमपि अस्माभिः केषुचित् प्रसङ्गेषु चर्चितः अस्ति सः नियमः, अग्रेपि मूले आगमिष्यति। एवं खलु। तत्र वार्तिकस्य अर्थः अग्रे वक्ष्यते। ततः पूर्वम् अस्य वार्तिकस्य पदच्छेदः कर्तव्यः। एवे इति सप्तम्यन्तम् इत्युक्तं मया, च इति अव्ययपदं वर्तते, अनियोगे इति सप्तम्यन्तं पदं भवति। नानियोगे, नानियोगः, अनियोगः, तस्मिन् अनियोगे इति। अग्रे कथयति, नियोगशब्दं व्याचष्टे, नाम नियोगशब्दस्य व्याख्यानं करोति इत्यर्थः। मूले उक्तं नियोगोऽवधारणमिति। नियोगः अवधारणं। नियोगशब्दस्य बहवः अर्थाः भवन्ति। तत्तच्छास्त्रानुसारं विधिशास्त्रानुसारं तत्तच्छास्त्रे भिन्नाः अर्थाः स्वीक्रियन्ते। प्रकृते नियोगशब्दस्य अवधारणम् इत्यर्थः स्वीक्रियमाणः वर्तते। अवधारणं नाम किं तदग्रे उच्यते। अन्ययोगव्यवच्छेदः अवधारणं भवति इति। नाम अन्यस्य कस्यचित् योगस्य व्यवच्छेदः यः भवति, एवं खलु, सः व्यवच्छेदः अवधारणम् इत्युच्यते। इदानीं तत्र अवच्छेदः यः भवति तस्यापि कः अर्थः इति सरलभाषया अस्माभिः यदि अवगन्तव्यं तर्हि अत्र उक्तमेव अस्ति, अवधारणम् इत्येकम्, अपि च निश्चितम् अथवा निर्णयः इत्यादयः अर्थाः, निर्णीतं, निश्चितम् इत्यादयः अर्थाः तत्र अवधारण इत्यस्य शब्दस्य अस्माभिः अवगन्तुं शक्यन्ते। अत्र तु उक्तं किमुक्तम्, अन्ययोगव्यवच्छेदः नाम अन्यस्य कस्यचित् योगस्य नाम कार्यस्य अथवा विधानस्य अथवा प्रसङ्गस्य व्यवच्छेदः नाम तस्य निवृत्तिः इति वा। एकस्य एव प्रवृत्तिः अथवा एकस्य एव निश्चितिः अथवा एकस्य एव निर्णयत्वम् अथवा निर्णयः इति अवधारणं भवति। स एव अवधारणं नियोगशब्देन अत्र उक्तं वर्तते इति बुद्धौ स्थापनीयम्। अग्रे कथयति, तदन्यस्मिन् अर्थे यः एव शब्दः, नियोगशब्दस्य तु अर्थः ज्ञातः, परन्तु नियोगात् भिन्नः यः अर्थः नाम अनवधारणम् इत्यर्थः। तत्र नियोगस्तु अवधारणं, परन्तु वार्तिके किमुक्तम्, अनियोगे नाम अनवधारणे नाम अनिश्चिततायां तत्र अनैश्चैत्ये अथवा तत्र
अनिर्णयत्वे अनिर्णये इति एतादृशः अर्थः अनियोग इत्यस्य शब्दस्य अवगन्तव्यः। तत्र उक्तं तदन्यस्मिन् अर्थे यः एव शब्दः तस्मिन् अकारात् परे नाम एव शब्दः यः अस्ति तत्र तस्मिन् एव शब्दे परतः तस्मिन् इत्यनेन किम् अवगन्तव्यं तस्मिन् एव शब्दे परतः नाम सः एव शब्दः यदा परतः भवति तदा अग्रे किं कथयति हलो क्षन्तव्यः मध्ये दूरवाणी आगता आसीत् आम् तामेव पङ्क्तिम् अनुवर्तयामः तदन्यस्मिन् अर्थे यः एव शब्दः नाम अवधारणात् भिन्ने अर्थे यः एव शब्दः प्रयुज्यते तस्मिन् अर्थात् तस्मिन् परतः सः एव शब्दः परतः अपेक्षितः अकारात् परे पूर्वं कः वर्णः अपेक्षितः पूर्वम् अकारः अपेक्षितः अकारात् परे पूर्वपरयोः पररूपमेकादेशः स्यात् इत्यर्थः तत्र पूर्वपरयोः स्थाने पररूपमेकादेशः एव भवति उदाह्रियते अग्रे किम् क्वेव भोक्ष्यसे इति उदाहरणं तु वस्तुतः साधनीयं क्वेव परन्तु तत्र अनवधारणार्थे समग्रं वाक्यम् अत्र उक्तं क्रियापदेन युक्तं क्वेव भोक्ष्यसे इति तर्हि तत्र क्व एव इति स्थितौ क्व इति अकारान्तं किञ्चन पदं वस्तुतः अव्ययं भवति ततः परतः एव इति अनियोगार्थे प्रयुज्यमानम् अव्ययम् अथवा शब्दविशेषः वर्तते अतः तत्र क्व इत्यत्र विद्यमानः यः अन्ते अकारः एव इत्यत्र विद्यमानः यः एकारः तयोः उभयोः पूर्वपरयोः पररूपमेकादेशः भवति वृद्धिं प्रबाध्य वृद्धिर्न भवति क्वैव इति न भवति क्वेव इत्येव भवति एवं खलु तत्र अर्थम् इतोपि स्फुटीकुर्वन् कथयति उदाहरणस्य अर्थं किं कथयति अत्र इति न निश्चिनुमः इत्यर्थः नाम अत्र एव भोक्ष्यसे इति निश्चयः नास्ति क्वापि भोक्ष्यसे गृहात् निर्गतः पृच्छ्यते भार्यया अथवा मात्रा भोः क्व त्वया भोजनं करिष्यते तर्हि क्वेव भोक्ष्यसे नाम निश्चितिः नास्ति उपाहारमन्दिरे वा अन्यत्र वा देवालये वा अथवा मित्रस्य गृहे वा क्वापि भोक्ष्यते निर्धारणं नास्ति भोजनं क्व करिष्यते इति निर्धारणं नास्ति अनवधारणमेव अस्ति नाम अनयोगत्वमेव अत्र वर्तते इति कथयति अग्रे क्व एव इति स्थिते वृद्धिं बाधित्वा अनेन वार्तिकेन पररूपम् एकारः एवं खलु तदेव उक्तः एव अयं विषयः वृद्धिः प्राप्तः भवति परन्तु अनेन वार्तिकेन तत्र पररूपमेकादेशः भवति अतः एव शब्दविषये इदम् अवधानं तत्र कर्तव्यम् तत्र अग्रे कथयति अनवक्लृप्ताविधि मूले पश्यन्तु अनवक्लृप्तौ एव शब्दः अनवक्लृप्तौ एव शब्दः इत्युच्यते नाम अनवधारणम् अनवक्लृप्तत्वं नाम अनवधारणत्वम् अवक्लृप्तत्वं नाम अवधारणत्वं नाम एव शब्दः यः वर्तते सः अनवक्लृप्तौ वर्तते क्व प्रकृते अस्मिन् उदाहरणे कस्मिन् उदाहरणे क्वेव भोक्ष्यसे इति एवं खलु क्लृप्तत्वमपि नियोगत्वम् नैव अवक्लृप्तत्वं नियोगत्वम् अनवक्लृप्तत्वम् अनियोगत्वं समीचीनम् अतः क्वेव भोक्ष्यसे इत्यत्र एव शब्दः यः प्रयुक्तः सः एव शब्दः अनवक्लृप्तार्थे वर्तते इत्यर्थः अर्थात् अनियोगार्थे वर्तते इति किमपि नास्ति विशिष्टशब्दान्तरं पर्यायः अत्र प्रयुक्तः वर्तते अर्थः स एव अस्ति अतः एव तत्र उक्तवान् व्याख्यायां पश्यन्तु अनवधारणे इत्यर्थः नाम अनवधारणे वर्तते अत्र कः एव शब्दः यच्च अनवधारणम् अनियोगशब्देन उक्तं वर्तते वार्तिके
एवं खलु। तदनन्तरं प्रत्युदाहरणं प्रस्तूयते वार्तिकस्य। किमुच्यते? अनियोगे किं? ततः उच्यते तवैव इति। नाम अनियोगे गम्यमाने एव एषा व्यवस्था। तत्र नियोगः यदि अस्ति, नाम निश्चितिः यदि अस्ति, अवधारणं यदि अस्ति, तर्हि तु पररूपं न, तर्हि वृद्धिरेव। एवं खलु। तत्र उच्यते, किमुच्यते इति चेत् अत्र अवधारणमेव वर्तते, तव एव इत्यत्र। एवं खलु। अतः अत्र वृद्ध्या एव भाव्यं, नाम तवेव भोक्ष्यसे। तत्र व्याख्याता कथयन् अस्ति, अत्र एव शब्दस्य अवधारणार्थत्वात् न तस्मिन् परे पररूपम्। अत्र निश्चितिः वर्तते। नाम तव गृहे एव भोक्ष्यते नान्यत्र इति। तत्र निश्चितिः जाता वर्तते, अवधारणम् अस्ति। अतः अवधारणे अर्थे तु गम्यमाने अकारात् तत्र अवर्णान्तात् शब्दात् परतः एव शब्दः यदि भवति तर्हि तु तत्र पररूपं न भवति, परन्तु यथा यथं प्राप्तं वृद्धिविधानमेव प्रवर्तते, तवैव इत्येव भवति इत्यर्थः। समीचीनम् इति एतावान् विशेषः एतद्वार्तिके वर्तते, एवे चानियोगे। भवतु इदानीं वयं तावत् अग्रिमं सूत्रम् उपसरामः। तत्र अग्रिमसूत्रस्य पृष्ठभूमौ कथयति व्याख्याता, नाम अवतरणिकायां कथयति किम्? अथ क्वचित् टेः पररूपं विधातुं टिसंज्ञामाह इति। नाम पररूपविधानं वयं कुर्वन्तः स्मः। केषुचित् प्रयोगेषु टिः यः भवति, नाम टिभागः यः भवति, टिसंज्ञा यस्य विहिता भवति, तस्य पररूपविधानाय इदानीम् आदौ टिः नाम कः अथवा टी नाम किम् इति बोध्यमानं वर्तते। तदर्थं प्रथमाध्यायस्थं सूत्रं प्रसङ्गौचित्यं दृष्ट्वा अत्र उपन्यस्यति, नाम कथयति। अचोन्त्यादिटि इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। अचः इति एकं पदं वर्तते, समीचीनम्। अन्त्यादि इति द्वितीयं पदं वर्तते, टि इति तृतीयं पदं वर्तते। ततः तत्र विभक्तिविधानं कर्तव्यं, विभक्तिविधानं ज्ञातव्यम्। अचः इत्यत्र षष्ठी विभक्तिः वर्तते, एवं खलु। तद्विषये कथयति व्याख्याता, अच इति निर्धारणे षष्ठी। निर्धारणषष्ठी अस्माभिः पूर्वं क्वचित् चर्चिता वर्तते सामान्येन। कारकप्रकरणे तु विशेषेण ससूत्रं पठिष्यते, यतश्च निर्धारणम् इति हि तदर्थं भवति सूत्रम्। अतः यतश्च निर्धारणे इत्यनेन सूत्रेण निर्धारणार्थे षष्ठी विभक्तिः भवति। तस्य सरलम् उदाहरणं पूर्वमपि कदाचित् चर्चितम्, अधुनापि चर्च्यते। यथा पुरुषाणां रामः श्रेष्ठः, कुतः एवमुच्यते? तत्र नाम अर्थः कः अस्य उदाहरणस्य इति चेत्, पुरुषेषु रामः श्रेष्ठः। तत्र निर्धारणं येभ्यः क्रियमाणं वर्तते, एवं खलु। तत्र षष्ठीविभक्तिः भवति। पुरुषेषु रामः श्रेष्ठः इत्यपि वाक्यं शुद्धमेव, परन्तु पुरुषाणां रामः श्रेष्ठः इत्यपि वाक्यं शुद्धमेव, यतः निर्धारणार्थे तत्र षष्ठीविभक्तिः विधीयमाना वर्तते, पक्षे सप्तमी अपि भवति। अतः पुरुषेषु रामश्रेष्ठः इत्यपि शक्यते प्रयोक्तुं, पुरुषाणां रामश्रेष्ठः इत्यपि शक्यते प्रयोक्तुं। तादृशनिर्धारणार्थे एव प्रकृते अपि षष्ठी विभक्तिः प्रयुक्ता वर्तते।
अचः अन्त्यादिति इति सूत्रे तत्र अचः इति षष्ठीविभक्तिः वर्तते। अतः निर्धारणषष्ठी नाम अच् वर्णेषु इति अर्थः तत्र अवगतः भवति। तदेव कथयन् अस्ति अच् इति निर्धारणे षष्ठी। समीचीनं। कथयति जातौ एकवचनं नाम अचः इति एकवचनं कुतः इति चेत् जातौ अच् काचित् जातिः वर्णविशेषस्य जातिः। तत्र अच्त्वं नाम स्वरत्वं तच्च सर्वस्मिन् स्वरवर्णेषु भवति। तेषाम् आकारः भिन्नः भिन्नः भवति, स्वरूपं भिन्नं भिन्नं भवति, परन्तु स्वराख्या या जातिः सा जातिः सर्वेषु अपि स्वरवर्णेषु भवति। यथा मानवः इति जातिवाचकः शब्दः तत्र एकत्वम् उपयुज्यते, बहुत्वमपि उपयुज्यते। पृथिव्यां मानवाः सन्ति इत्यपि उपयुज्यते, पृथिव्यां मानवः अस्ति इत्यपि प्रयुज्यते। पृथिव्यां मानवः अस्ति इति उदाहरणेन इत्युदाहरणेन एव तत्र सर्वेषामपि मानवानां ग्रहणम् एकवचनेनापि सम्भवति। यथा तद्वत् प्रकृते अपि अचः इत्यत्र नाम जातौ एकवचनमेव प्रयुक्तं वर्तते। यद्यपि अचाम् इत्यपि प्रयोक्तुं शक्यते, परन्तु जातौ एकवचनस्यापि व्यवस्था वर्तते। वयं तां व्यवस्थामपि अग्रे पठिष्यामः। इतोपि सूक्ष्मतया तत्र जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम् इति सूत्रपठनवेलायां समासेषु अयं विषयः अस्माभिः इतोपि स्फुटीकरिष्यते। भवतु नाम इदानीम् अग्रे अन्त्यादि इति पदं खलु प्रयुक्तं सूत्रे, तस्य पदस्य विग्रहं प्रदर्शयति व्याख्याता। कथं पश्यन्तु। अन्ते भवः अन्त्यः एवं खलु। अन्त्यः आदिः यस्य तद् अन्त्यादि इति विग्रहः एवं खलु। अन्ते भवः अन्त्यः, सः अन्त्यः आदिः यस्य इत्यत्र इति उच्यते इति विग्रहे अवधानं कर्तव्यं। यः अन्त्यः वर्तते सः अन्त्यः आदिः यस्य तद् अन्त्यादि इति भवति। तद् उदाहरणेषु वयम् इतोपि स्फुटीकरिष्यामः। कथयति शकन्ध्वादिषु विषय नैव एतद् अग्रे वार्तिकमेव आरब्धम्। भवतु नाम वार्तिकस्य भिन्नस्य वार्तिकस्य तु वयम् अग्रे आरप्स्यमाणवार्तिकस्य विषये तु पश्चात् चर्चां करिष्यामः। सद्यः तत्र अचोन्त्यादिटि इत्यत्र सूत्रार्थः यः उक्तः सः द्रष्टव्यः। पश्यन्तु किं लिखति। अचां मध्ये यः अन्त्यः सः आदिः यस्य तट्टि संज्ञः स्यात्, तस्य टि इति संज्ञा भवति इति। कस्मिंश्चित् शब्दे बहवः अचः भवन्ति, तेषु अज्वर्णेषु यः अन्तिमः अच्वर्णः भवति तस्य अच्वर्णस्य टि इति संज्ञा भवति। परन्तु किमुक्तम्, अचां मध्ये यः अन्त्यः नाम अन्त्यः अपेक्षितः सः अच्, सः आदिः यस्य, सः यस्य आदिः भवति। यस्य आदिः भवति तत्सहितस्य समुदायस्य टिसंज्ञा भवति इत्यपि अत्र स्पष्टतार्थं मया उच्यते, तच्च ज्ञातव्यम्। अहं द्वित्राणि उदाहरणानि अत्र कथयामि। राम इति प्रातिपदिकं समीचीनं। राम इत्यस्मिन् प्रातिपदिके तत्र मकारात् परतः विद्यमानः यः अ इति वर्णः सः अन्त्यः अच् वर्तते। यद्यपि अत्र कति अचः सन्ति इति पृच्छामः चेत् आहत्य द्वौ अचौ स्तः। रेफोत्तरवर्ती आ इति एकः अच्, मकारोत्तरवर्ती अ इति च अपरः अच्। अतः प्रकृते
द्वौ अचौ स्तः तयोः द्वयोः अचोः अन्त्यः अच् अस्ति मकारात् परतः अ इति। तस्य टि संज्ञा भवति। परन्तु अत्र जिज्ञासा स्यात्, भोः किम् अत्र भवता अधुनैव उक्तः यः सूत्रार्थः ग्रन्थकारेण सः सङ्गच्छते वा न वा? अस्तु परिशीलयामः, पश्यामः किं कथयति। अचां मध्ये यः अन्त्यः नाम अजवर्णेषु यः अन्त्यः अच् वर्णः वर्तते, यः अन्त्यः अच् वर्तते, राम इत्यत्र अन्त्यः अ, सः आदिः यस्य, सः कस्मात् कस्यचित् आदिः वर्तते वा इति चेत् न, सः तु राम इति प्रातिपदिके अन्त्यः एव दृश्यते। तर्हि अस्य टि संज्ञा न स्यात् खलु। तर्हि अस्तु, अस्य टि संज्ञा, यद्यपि अस्य टि संज्ञा भवति, कथं भवति तत् पश्चात् वक्ष्यामि, परन्तु इदानीं भवतां जिज्ञासायाः उपशमनार्थं तत्र तादृशम् उदाहरणम् अहं प्रस्तौमि यत्र अन्त्यः अच् कस्यचित् आद्यः भवति, कस्माच्चित् आदौ अथवा आदिः भवति, कस्यचित् आदिः भवति। तादृशम् उदाहरणम् अहं कथयामि। राजन् इति, एवं खलु, अथवा महात्मन् इति स्वीकुर्वन्तु। राजन् महात्मन् यत्किमपि महात्मन् इति स्वीक्रियताम्। महात्मन् इत्यत्र मकारात् परतः एकः अच् प्रथमः, हकारात् परतः द्वितीयः आ इति द्वितीयः अच्, ततः त्मन् इत्यत्र महात्मन्, त्मन् इत्यत्र मकारात् परतः अन्त्यः च अच् वर्तते। भवन्तः विलिख्य द्रष्टुं शक्नुवन्ति। त्रयः स्वराः महात्मन् इत्यस्मिन् प्रातिपदिके अथवा इत्यस्मिन् शब्दे वर्तन्ते। तत्र अन्त्यः स्वरः अथवा अन्त्यः अच् कः इति चेत् त्म इत्यत्र मकारात् परतः विद्यमानः अ अन्त्यः अच् वर्तते। समीचीनम्। सः आदिः यस्य, सः कस्य आदिः वर्तते? न इति व्यञ्जनस्य आदिः वर्तते। अतः तट्टिसंज्ञः स्यात् इति। नाम सः यस्य आद्यः वर्तते तत् सहितस्य टिसंज्ञकः भवति। नाम तत्र अन् इति एतावान् भागः टिसंज्ञकः भवति। स्पष्टं किल? अस्तु, तर्हि पूर्वं काचित् जिज्ञासा आसीत्। राम, बालक, रमा, श्याम इत्यादिषु प्रातिपदिकेषु, दधि, वारि, मुनि इत्यादिषु प्रातिपदिकेषु अन्त्ये अच् दृश्यते, परन्तु सः कस्यापि आदिः न दृश्यते, सः तु सर्वान्ते दृश्यते। तर्हि तस्य टिसंज्ञा कथम् इति चेत् तस्य टिसंज्ञा अपि भवति, अपेक्षिता च क्वचित्, न सर्वत्र अपेक्षिता इति न, परन्तु शास्त्रे क्वचित् एतादृशपररूपविधानादिषु तादृशानां येषाम् अन्ते केवलः स्वरः एव दृश्यते, सः कस्याचित् आद्यः न दृश्यते, तादृशानाम् अपि तत्र टिसंज्ञा भवतु एतदर्थं तत्र काचित् व्यवस्था आश्रीयते। सा व्यवस्था सद्यः अत्र नोक्ता वर्तते, परन्तु अत्र यानि उदाहरणानि साधनीयानि वर्तन्ते तेषाम् उदाहरणानां साधनाय सा व्यवस्था अत्र निश्चयेन नूनमेव ज्ञातव्या, अन्यथा अग्रे अचिरेण एव यानि उदाहरणानि अस्माभिः साधनीयानि वर्तन्ते तेषु उदाहरणेषु विषयः कदाचित् भ्रमाय कल्पते। मित्राणि, राम इत्यस्मिन् प्रातिपदिके यः अन्त्यः अ इति वर्णः वर्तते तस्य तत्र टिसंज्ञा भवति, परन्तु तत्र कश्चन न्यायः आश्रीयते। सः न्यायः व्यपदेशिवद्भावन्यायः अथवा व्यपदेशिवद्भावव्यवस्था तत्र आश्रीयते। व्यपदेशेन सः कस्यचित् आद्यः अथवा कस्यचित् आदिः गृह्यते। व्यपदेशिवद्भावो नाम एकस्मिन्नेव आदित्वस्यापि मध्यत्वस्यापि अन्त्यत्वस्यापि
अध्यारोपः अतिदेशः वा क्रियते, विशिष्टः अपदेशः व्यपदेशः, विशिष्टः अध्यारोपः तस्मिन्नेकस्मिन्नेव यदि क्रियते तर्हि सः व्यपदेशः इत्युच्यते। नाम अत्र विद्यमानः यः अकारः वर्तते, राम इत्यत्र अन्त्यः यः अकारः वर्तते, सः अन्ते दृश्यते यः अकारः, स एव आदिः, स एव स्वस्य मध्यमः, स एव स्वस्य अन्त्यः इति अतिदेशविशेषः, व्यपदेशविशेषः अत्र क्रियते। लोकात् अयं न्यायः व्याकरणे आश्रीयते। यथा कञ्चन पृच्छामः, भवतः कति पुत्राः सन्ति, अथवा कश्चन अज्ञात्वा वदति, भोः भवतः 3 पुत्राः सन्ति वा? तर्हि सः स्वकीयं पुत्रं दर्शयन् कथयति, भोः अयमेव मम प्रथमः, अयमेव द्वितीयः, अयमेव मम तृतीयः। नाम अयमेव मम आद्यः, अयमेव मध्यमः, अयमेव च मम तृतीयः, अथवा अयमेव मम जायान्, अयमेव मम कनियान्, अयमेव मम मध्यमः, अयमेव मम कनियान् इति एवं रीत्या लौकिकानि उदाहरणानि आदाय अस्मिन् तत्र व्यपदेशिवद्भावविषये तत्र भाष्यकारेण महाभाष्यग्रन्थे व्याख्यातं वर्तते। तत्र अत्रापि सैव रीतिः आश्रीयते। नाम रामे इत्यस्मिन् अन्त्यः यः अकारः, सः अकारः स्वस्य एव आद्यः तत्र परिकल्प्यते, यद्यपि सः एक एव, अतः सः स्वस्य एव आद्यः परिकल्प्यते, सः स्वस्य एव च अन्त्यः भवति। अतः स्वस्य एव सः आद्यः भवति इति कृत्वा, नाम सः स्वयमेव स्वस्य अन्ते भवति, स्वयमेव स्वस्य अन्ते भवति यदि, तर्हि स्वयमेव सः स्वस्य आदिरपि भवति। यथा राजन् इत्यत्र अन् इत्यत्र नकारस्य आदिः अकारः, परन्तु एषः राम इत्यत्र विद्यमानः यः अन्ते सः स्वस्यैव आद्यः भवति, स्वस्यैव आदिः भवति। यद्यपि तत्र अकारद्वयम् अकारत्रयम् इत्येवं किमपि नास्ति, तथापि सः स्वस्य एव आदिः तत्र परिकल्प्यते, तावदेव सः अतिदेशः इत्युच्यते अथवा व्यपदेशः इत्युच्यते। व्यपदेशिवद्भावव्यवस्था सा उच्यते। अतः एतेन किम् अवगन्तव्यं, शास्त्रप्रक्रियायाः निर्वाहाय तस्मिन् प्रातिपदिके यः अन्त्यः वर्तते स्वरः, सः स्वरः व्यपदेशिवद्भावेन स्वस्य एव आदिः भवति इति परिकल्प्यते। अतः तस्यापि टिसंज्ञा उच्यते इति बुद्धौ स्थापनीयम्। एवं किल? एवञ्च सद्यः अत्र अयं विशेषः कुतः उक्तः इति चेत्, अग्रे यानि उदाहरणानि आगमिष्यन्ति तेषु अस्य सिद्धान्तस्य अपेक्षा वर्तते। भवतु तर्हि टिसंज्ञा का भवति, कस्य च वर्णस्य भवति इति अयं विषयः अस्माकं स्पष्टतां गतः। टिसंज्ञायै स्वरः निश्चयेन अपेक्षितः। सः स्वरः कस्यचित् आदिः भवेत्। यस्मात् सः आदिः वर्तते अथवा यस्य सः आदिः वर्तते तत्सहितस्य तस्य आद्यस्य स्वरस्य टिसंज्ञा भवति इति स्मर्तव्यम्। भवतु इदानीम् अत्र अग्रे वार्तिकम् आरभ्यते। वार्तिकं भवति एवं: शकन्ध्वादिषु पररूपं वाच्यम् इति। तत्र शकन्ध्वादिषु इति एकं पदं भवति सप्तम्यन्तं। शकन्धु आदिः येषां ते शकन्ध्वादयः कश्चन गणः। तत्र केचन शब्दाः पठिताः। कीदृशाः शब्दाः? शक, कर्क, तत्र शकन्धु, कर्कन्धु, कुलटा, सीमन्तः, मनीषा, हरीशा, लाङ्गलीशा, पतञ्जलिः, सारङ्गः, मार्तण्डः इति एतादृशाः शब्दाः पठिताः। तेषां शब्दानाम् अत्र अस्माभिः उदाहरणानि अपि अचिरेण एव द्रक्ष्यन्ते। एवं किल? एवं तर्हि तत्र वार्तिकेन उच्यते
शकन्ध्वादिषु नाम शकन्ध्वादिगणे पठिताः सन्ति ये शब्दाः, अग्रिमं पदमस्ति पररूपं, तद् विधीयमानं प्रथमान्तं वर्तते, वाच्यं तदपि प्रथमान्तं वर्तते। समीचीनं। वार्तिकस्य अर्थः व्याख्यात्रा कथमस्ति उच्यमानः तत् पश्यामः। कथयति शकन्ध्वादिषु विषये तत्सिद्ध्यर्थं पूर्वपरयोः पररूपं वक्तव्यम् इत्यर्थः। एवं किल? नाम शकन्ध्वादिषु विषये, शकन्ध्वादिषु यः विषयः, तत्र कः विषयः? तत्र केचन शब्दाः पठिताः इत्यर्थः। तेषां शब्दानां सिद्ध्यर्थं पूर्वपरयोः स्थाने पररूपम् इत्याख्यः एकादेशः वक्तव्यः इति शकन्ध्वादिषु पररूपं वाच्यम् इत्यस्य वार्तिकस्य अर्थो भवति। एवं किल? अग्रे कथयति ततश्च, व्याख्यातारं पश्यन्तु, ततश्च शकादिशब्दानां टेः अचिपरे, नाम शकादयः ये शब्दाः वर्तन्ते तेषां टि भागः यः भवति तस्मात् अचिपरे, नाम अच् यदा परतः भवति तदा, एवं खलु? तत्र टेश्च परस्य अचश्च स्थाने, नाम टेः च परतः यः अच् भवति तस्य स्थाने, तयोः उभयोः स्थाने पररूपमेकादेशः इति अर्थात् लभ्यते। नाम एतादृशः अर्थः अत्र उपलब्धः भवति इति। एवं खलु? शकन्ध्वादिशब्दाः ये वर्तन्ते ते तत्र टेः अचिपरे, नाम टिभागात् यदा अच् परतः भवति, अथवा टेश्च परस्य अचः, नाम टीरूपः यः अच् भवति तस्माच्च यः परतः अन्यः कश्चन अच् भवति, तयोः उभयोः स्थाने पररूपमेकादेशो भवति इति वार्तिकस्य अर्थः भवति। तत्र उदाहरणेषु इतोपि स्पष्टः विषयः भविष्यति। कथयति आत् इत्यनुवृत्तौ, नाम आदुगुणः एतस्मात् अत्र आत् इत्यनुवर्तते। शकन्ध्वादिगणे सीमन्त इत्यादि कतिपयरूपाणाम् असिद्धेः, नाम आदुगुणः इत्यतः आत् इति नानुवर्तते इत्युच्यते। यदि आत् इति अनुवर्तेत तर्हि तु सीमा, तत्र सीमन् अन्तः, एतेषां तु सीमन् अन्तः सीमन्तः, सीमन् अन्तः इत्यत्र सीमन् इति पूर्वपदस्य अकारान्तत्वं तु न वर्तते। अकारान्तत्वं यदि नास्ति तर्हि तु तत्र पररूपमेव न स्यात्। अपेक्षितः प्रयोगः यः वर्तते सीमन्तः इति प्रयोगः न स्यात्। एवं मनस् ईशा मनीषा तत्रापि पररूपं न स्यात्। एवं खलु? अतः अत्र टेः परतः यदा स्वरः भवति तदा पूर्वपरयोः स्थाने पररूपमेकादेशः भवति इत्युच्यते। आत् इत्यस्य अत्र अनुवर्तनं न भवति इति स्फुटीक्रियते। समीचीनं। यथा शकन्ध्वादिगणे केचन शब्दाः तादृशाः ये पूर्वपदत्वेन ये पठिताः ये अकारान्ताः सन्ति, तेषां तु आत् इति ग्रहणेन कदाचित् रूपसिद्धिः जायेत, परन्तु केचन शब्दास्तावत् तादृशाः सन्ति पठिताः ये अकारान्ताः न सन्ति, यथा सीमन्, मनस् एतादृशाः, अतः तेषामपि सिद्धिर्भवतु। तदर्थं तत्र पूर्वपदस्य अन्ते यः टिभागः सः एव अत्र परिगण्यते। टि च किं भवति अथवा टिः कः भवति इति अस्माभिः उपरि पठितमेव। समीचीनं। ततः तदाह किमाह तच्च टेः, नाम वार्तिकम् उक्त्वा अग्रे कथयति तच्च टेः, नाम टेः पररूपं भवति इति। नाम
शकन्ध्वादिषु शकन्ध्वादिगणे पठिताः ये शब्दाः तेषु शब्देषु तत्र समस्तपदत्वेन शब्दाः पठिताः, तेषु समस्तपदेषु पूर्वपदत्वेन यः शब्दः वर्तते तस्य यः टिभागः वर्तते सः टिभागः अचिपरतः पररूपं प्राप्नोति इति अर्थः। शकन्ध्वादिगणं पठति, शकन्धुरित्यादिना नाम गणे पठितान् शब्दान् एव साक्षात् तेषां शब्दानामेव अत्र पाठं करोति। इमानि एव च उदाहरणानि भवन्ति इत्यपि वयं जानीमः। तत्र प्रथमम् उदाहरणं शकन्धुः इति। एवं खलु, तत्र शकन्धुः इत्यस्य विग्रहः प्रदर्श्यते। शकानाम् अर्थात् देशविशेषाणाम् अन्धुः, अन्धुः नाम कूपः इति विग्रहः। कस्य विग्रहः? शकन्धुः इत्यस्य विग्रहः। शकानाम् अर्थात् देशविशेषाणाम् अन्धुः, अन्धुः अर्थात् कूपः शकन्धुः इत्युच्यते। एवं खलु। अतः शक आम् अन्धु सु षष्ठीविभक्तिः खलु वर्तते, षष्ठीसमासः खलु अत्र वर्तते। प्रातिपदिकसंज्ञा सुबुलुक् शक अन्धु इति स्थिते सवर्णदीर्घे प्राप्ते, सवर्णदीर्घः प्राप्तः भवति, परन्तु सवर्णदीर्घः अत्र अनिष्टः। शकान्धुः इति प्रयोगः नापेक्षितः, प्रयोगस्तु शकन्धुः इत्येव अपेक्षितः। अतः कथयति सवर्णदीर्घे प्राप्ते अनेन पररूपं। शक अन्धु इत्यत्र शक इत्यत्र टिभागः कः? ककारात् परतः विद्यमानः अ इत्यस्य टिसंज्ञा वर्तते। ततः परतः अन्धुः इत्यस्य आद्यः वर्णः स्वरवर्णः अस्त्येव। अतः तत्र टेः पररूपं भवति। शक इत्यत्र विद्यमानः यः टिभागः सः पररूपं गृह्णाति, अर्थात् अ इत्येव लभ्यते। तर्हि का स्थितिः जायते? शक् अन्धु मेलनेन शकन्धु सुप्रत्ययः सस्य ऋत्वे विसर्गे सति शकन्धुः इति रूपं सिद्ध्यति। तत्र कथयति अग्रे, अत्र शकशब्दे द्वौ अचौ। एवं खलु, शकारात् परतः एकः, ककारात् परतः च अपरः। तत्र अन्त्यः अच् ककारात् अकारः। एवं खलु, तदादिः अकारः एव आद्यन्तवदेकस्मिन् इति वचनात्। व्यपदेशिवद्भावः केन सूत्रेण क्रियते? आद्यन्तवदेकस्मिन् इति सूत्रम् अग्रे पठिष्यते। तदेव या व्यवस्था मया पूर्वमुक्ता सा एव अत्र उच्यमाना वर्तते। आद्यन्त नाम एकस्मिन्नेव आद्यन्तवद्भावः आरोप्यते इत्यर्थः। अतः प्रकृते आद्यन्तवदेकस्मिन् इत्यनेन सूत्रेण शक इत्यत्र विद्यमानः ककारात् परतः अकारः स एव तदादिः, नाम तस्य आदिः तदादिः, तस्य स्वस्य एव आदिः सः भवति। एवं रीत्या व्यपदेशेन अतिदेशविशेषेण। तच्च पूर्वं विस्तरेण मया चर्चितमेव। अग्रे उक्तम् एवम् अग्रेपि द्रष्टव्यं, नाम अग्रे अन्येषु रूपेषु अपि एवं रीत्या द्रष्टव्यं भवति। नाम यत्र यत्र टिभागस्य निर्णयः कर्तव्यः तत्र सर्वत्र एवमेव ज्ञातव्यम् इत्यर्थः। एवं किल। अन्यदुदाहरणं दीयते, कर्कन्धुः इति। कर्काणां राज्ञां केचन राजानः तेषां कर्क इति संज्ञया व्यवहारो भवति। अतः कथयति कर्काणां राज्ञाम् अन्धुः इति विग्रहः। अत्रापि कर्क अन्धुः इति स्थिते पररूपं भवति इति उच्यते अग्रे। अतः पूर्वपरयोः स्थाने पररूपमेकादेशः भवति। कर्कन्धुः इत्येव भवति, सवर्णदीर्घः तु न भवति, अन्यथा कर्कान्धुः इति अनिष्टः प्रयोगः स्यात्। तृतीयं पदं पठ्यते शकन्ध्वादिगणे कुलटा इति। तत्र आदौ अटा इत्यस्य एव रूपसिद्धिं कथयति अटगतौ इति। ततः पचाद्यच् नाम पचातिगणे
अयं धातुः पठितः कः अट् इति धातुः अतः नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः इत्यनेन सूत्रेण अत्र अच् इति प्रत्ययः क्रियते। अतः तत्र अट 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 इति अकारः तत्र इति संज्ञकः अट अट अकारान्तत्वं सम्पद्यते। ततः टाप् स्त्रियां टाप् अटति अटति इति अटा। तर्हि तत्र शब्दः तु पदं तु अस्माभिः साधनीं कुलटा। तदर्थम् अत्र समासः ज्ञातव्यः। समग्रं पदं समग्रस्य पदस्य समस्तपदस्य विग्रहः ज्ञातव्यः। तच्च अग्रे करोति विग्रहं करोति। कुलटानां क्षन्तव्यः कुलानाम् अटा इति विग्रहः। एवं खलु षष्ठीसमासः। कुलानाम् अटा कुलटा भवति। अग्रे कथयति भिक्षार्थं व्यभिचारार्थं वा नाम या भिक्षायाः याचनाय अथवा व्यभिचारस्य करणाय वा भिक्षार्थं व्यभिचारार्थं वा या गृहान् अटति। गृहशब्दः पुल्लिङ्गे अपि प्रयुक्तः वर्तते अत्र। या गृहान् अटति सा कुलटा। एवं खलु नाम गृहेषु सर्वत्र एतत् कार्यद्वयप्रयोजनेन या गच्छति सा कुलटा भवति इति। अग्रे कथयति कुलान्यटतीति विग्रहे तु कर्मण्यण् तत्र उपपदसमासः कर्तव्यः इत्यर्थः। कुलानि इति उपपदपूर्वकत्वात् अट इति धातोः अण प्रत्ययः तत्र कर्तव्यः। एवं खलु अतः तत्र कुल अट् अ अणि सति तर्हि तत्र उपधावृद्धिरपि स्यात् खलु। कुल आट् इति स्यात् तर्हि तु यदि कर्मणि अण आश्रितः। अतः कर्मणि अण यः आश्रियमाणः वर्तते व्याख्यात्रा तद् चिन्तनीयम् इति मम भाति। अतः पूर्वं या व्युत्पत्तिः दर्शिता सा व्युत्पत्तिः अधिका युक्ता भाति मम। यतः तत्र कर्मण्यण् इत्युच्यते खलु। कुतः नाम मम अत्र का जिज्ञासा जाता वर्तते यथा कुम्भकारः इति साध्यते अस्माभिः। तत्र णिति अणि परतः कृ इत्यत्र यः ऋवर्णः तस्य ऋवर्णस्य वृद्धिः जायते आर् इति रूपेण। एवं किल। अतः कुम्भ क आर् अ कुम्भकार इति सिद्ध्यति। तर्हि कुलानि अटति इत्यत्र कुल उपपदत्वात् अटधातोः अण इति प्रत्ययः यदि कृतः तदेव कथयति खलु कुलान्यटति इति विग्रहे तु कर्मण्यणिति भवति इति। तर्हि तु अत उपधायाः इति सूत्रं किं कथयति उपधायाः अतः वृद्धिः स्यात् ङिति च प्रत्यये परतः। अट इत्यत्र उपधा वर्णः यः वर्तते सः उपधावर्णः अट् इति धातौ यः अकारः वर्तते सः। अतः तस्य दीर्घः स्यात्। दीर्घः यदि स्यात् तर्हि तु आट् इति प्रयोगः स्यात्। आट् इति स्यात् तर्हि तु कुल अटा इति न स्यात् कुल आटा इति स्यात् कुलाटा इति स्यात्। अथवा अयं धातुः अदन्तः यदि कः अट इति धातुः अदन्तः अस्ति वा न वा तदर्थं तु एकवारं द्रष्टव्यं। धातुपाठः अस्तु तदपि पश्यामि। नैव मया धातुपाठः दृष्टः। अयं धातुः अदन्तः न दृश्यते। टकारान्तः एव अयं धातुः। नाम अकारः यः तत्र दृश्यते सः तु इत्संज्ञत्वात् लोपं प्राप्नोति। अनुनासिकः सः वस्तुतः सः अकारान्तः नास्ति। अतः एषा व्युत्पत्तिः या अत्र उच्यमाना वर्तते अथवा अयं विचारः यः उच्यमानः वर्तते सः चिन्तनीयः। अथवा तत्र अतोपधायाः इत्यस्य निवृत्तेः कश्चन प्रकारः स्याद्वा तर्हि तु अत्र सङ्गतिः स्यात्। अन्यथा अत्र विसङ्गतिः दृश्यमाना अस्ति। अतः चिन्तनीयम् एतत्। अग्रे कथयति कर्मण्यणि टिड्ढाण इति ङीप् स्यात्। तर्हि यदि
अत्र अण एव न स्यात्। तर्हि तु अण न भवितुमर्हति इति न, परन्तु तर्हि आट् इति प्रयोगः भविष्यति इत्यर्थः। कुलाटा इति भविष्यति, कुल आट इति, अट इति न लप्स्यते इति। अतः ङीपः प्रसक्तिरपि अत्र चिन्तनीया इति मे भाति। अस्तु, श्रोतॄणां भवतां किञ्चन अत्र समाधानं यदि स्यात् तर्हि अवश्यं कथयेयुः। भवतु, प्राक्तन व्युत्पत्तेः अनुसारं तु अत्र वयं नाम तत्र अटाशब्दम् आदौ निर्माय ततः परं तत्र कुलानाम् अटा एवं रीत्या विग्रहं तत्र कर्तुं शक्नुमः। तदनुसारम् अत्र कुल अटा इति विग्रहः जायते। कुल अटा इत्यस्मिन् विग्रहे तत्र सवर्णदीर्घः प्राप्तः भवति, परन्तु सवर्णदीर्घः न भवति, पररूपमेव भवति। अतः कुलटा इत्येव तत्र प्रयोगः व्यवह्रियते इति बुद्धौ स्थापनीयम्। मित्राणि, एवञ्च अस्य वार्तिकस्य एतद् उदाहरणद्वयमेव वयम् अत्र अद्य उदाहरणत्रयं शकन्धुः, कर्कन्धुः, कुलटा, अग्रिमाणि उदाहरणानि अस्माभिः अग्रिमपाठे चर्चयिष्यन्ते। अद्यतनपाठाय वयम् अद्यैव अत्रैव विरामं यच्छन्तः स्मः। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अच्सन्धिप्रकरणस्यास्य 43 पाठः एषः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।